इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द्र शर्मा। आदौ मुख्य वार्ताः। देशे द्वादशतः चतुर्दश वयोवर्गीयाणां बालानां सूच्यौषधीकरणं अद्य प्रभृति समारप्स्यते। यूक्रेनस्य शीर्षवार्ताकारः विज्ञापितवान् यत् रूसदेशेन वार्ताक्रमः अद्यापि सततं प्रवर्तयिष्यते। आम आदमी पार्टी इति दलस्य नेता भगवंत मानः अद्य पंजाबस्य मुख्यमंत्री पदस्य संवैधानिक वचनोक्तिं स्वीकरिष्यति। अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 58 लक्षोत्तर 80 कोट्युत्तर 1 अब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। देशे द्वादशतः चतुर्दश वयोवर्गीयाणां बालानां सूच्यौषधीकरणं अद्य प्रभृति समारप्स्यते। एतेभ्यः वयोवर्गीयेभ्यः बालेभ्यः केवलं कोर्बेक्स इत्याख्यं कोविड सूच्यौषधं प्रदास्यते। केन्द्रीयः स्वास्थ्य सचिवः राजेश भूषणः एतस्मिन् विषये राज्याणां अथ केन्द्रशासित प्रदेशानां च मुख्य सचिवेभ्यः प्रशासकेभ्यश्च पत्रं विलिखितवान्। असौ विज्ञापितवान् यत् षष्ठी वयोवर्गात् अधिकेभ्यः पात्रजनेभ्यः अपि अद्य प्रभृति सूच्यौषधस्य शक्तिवर्धन परं अंशप्रदानं प्रदास्यते। एषा सूच्यौषध मात्रा सूच्यौषधस्य द्वितीय मात्रा प्रदानस्य 9 मासानन्तरं गृहीतुं शक्यते। राजेश भूषणः एतदपि प्रोक्तवान् यत् देशे साम्प्रतं यावत् प्रायशः 95% पात्रजनेभ्यः सूच्यौषधस्य प्रथमा मात्रा अथ च 80% पात्रजनेभ्यः उभे मात्रे प्रदत्ते। यूक्रेनस्य शीर्षवार्ताकारः विज्ञापितवान् यत् रूसदेशेन वार्ताक्रमः अद्यापि सततं प्रवर्तयिष्यते। यूक्रेनस्य राष्ट्रपतेः व्लोदिमिर जेलेंस्की वर्यस्य मुख्यः परामर्शदाता माइखैलो पोडोलिकः आभासीय माध्यमेन वार्ताकारैः सह संवादे विज्ञापितवान् यत् उभयोः देशयोः अनुवर्तमानः वार्ताक्रमः अतीव काठिन्यरूपो वर्तते। असौ प्रोक्तवान् यत् वार्तायां मूलभूतः अन्तर्विरोधः सम्प्राप्तः, परं उभयोः देशयोः मध्ये सहमति परा सम्भावना अपि निश्चितरूपेण वर्तते। अवधेयास्पदं यत् उभयोः देशयोः वार्ताकारैः प्रबला आशा प्रकटिता, परं वार्तायाः न किमपि विवरणम् उभाभ्यां प्रकटितम्। आम आदमी पार्टी इति दलस्य नेता भगवंत मानः अद्य पंजाबस्य मुख्यमंत्री पदस्य संवैधानिक वचनोक्तिं स्वीकरिष्यति। एषः कार्यक्रमः नवांशहर जनपदस्य खाटरकला इति ग्रामे समायोजयिष्यते। अवधेयास्पदं यत् स्वतंत्रता सेनानिनः भगत सिंहस्य पैतृक ग्रामः एषः वर्तते। कार्यक्रमः एषः प्रातः 10 वादने भविता। आम आदमी पार्टी इति दलस्य संयोजकः अरविन्द केजरीवालः नैके अन्य नेतारश्च कार्यक्रमे एतस्मिन् समुपस्थिताः भविष्यन्ति। अन्ते च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 58 लक्षोत्तर 80 कोट्युत्तर 1 अब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् गतदिने देशे प्रायशः 54,000+16,00,000 जनाः कोरोना सूच्यौषधानि स्वीकृतवन्तः। एतदपि विज्ञापितं यत् देशे साम्प्रतं यावत् 14,00,000+2 कोटिमितेभ्यः कोरोना सूच्यौषधस्य शक्तिवर्धनपरं अंशप्रदानं समंकितम् इति वार्ताः।